इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् गभस्तिनेमिस्तत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृत् गुरुः गभस्तिनेमिः इति अत्र आद्यं नाम गभस्तिचक्रस्य नेमिरिव नेमिः नेमिरिव स्थितः इति गभस्तिनेमिः इति शब्दस्य विग्रहः। गभस्तिः इत्यस्य अर्थः कः इति चेत् दीप्यते इति गभस्तिः रश्मिः इत्यर्थः। भासधातोः तिप्रत्ययः। तर्हि गभस्तिसमूहस्य गभस्तिव्यूहस्य मध्ये सूर्यरूपेण नेमिरिव स्थितः यथा रथचक्रस्य नेमिस्तिष्ठति तद्वत् गभस्तिचक्रस्य मध्ये सूर्यरूपेण अयं नियन्ता स्थितः इति कृत्वा भगवान् गभस्तिनेमिः इति शब्देन स्तूयते। गभस्तिनेमये नमः इति। तदनन्तरं सत्त्वस्थः इति शब्दः। तत्त्वे तिष्ठति इति सत्त्वस्थः। सत्त्वं रजस्तम इति प्रकृतेस्त्रयो गुणाः प्रसिद्धाः। तत्र सत्त्वं सर्वस्यापि उत्कर्षहेतुः ज्ञानस्य हेतुः सत्त्वगुणः। ततो भावः सत्त्वम् इति भावार्थप्रत्ययं कृत्वा सत्त्वशब्दः निष्पादनीयः। तस्मिन् सत्त्वगुणे प्राधान्येन तिष्ठति भगवान्। यतो हि सत्त्वगुणाभिवृद्धिं विना भगवत्स्वरूपं साक्षात्कर्तुं वा साक्षात्कर्तुं भगवदानुकूल्यं सम्पादयितुं वा अस्माभिर्न शक्यते इति सर्वेषाम् आस्तिकशास्त्राणाम् उपदेशः दृश्यते। तस्मात् भगवान् सत्त्वे तिष्ठति इति सत्त्वस्थः इति व्याख्यानं सम्भवति। तत्त्वस्थाय नमः। तदनन्तरं सिंहः इति। सिंहशब्दस्य भगवान् सिंहो भवति वा इत्युक्ते भवति। नृसिंहावतारे भगवतः अर्धं सिंहस्वरूपम् अस्माभिः पुराणेषु अवगम्यते। तर्हि भगवान् सिंहस्वरूपं धृत्वा हिरण्यकशिपोः निग्रहाय समागतः इति सिंहशब्देन भगवान् स्तोतुं शक्यः। अथवा सिंहवत् विक्रमशाली इत्यर्थे अपि गौण्यावृत्त्या सिंहशब्दः प्रयुज्यते। तत्र हिसि धातोः वर्णव्यत्ययं कृत्वा सिंहशब्दः निष्पादनीयः इति व्याकरणशास्त्रे प्रसिद्धं। सिंहाय नमः। अनन्तरं भूतमहेश्वरः इति शब्दः। भवन्ति इति भूतानि प्राणिनः इत्यर्थः। भूधातोः कर्तरि कतप्रत्ययः। महच्छब्दस्तु बहुवारं पूर्वमेव व्याख्यातः। महधातोः अत्प्रत्ययः महान् इति। ईश्वरशब्दोऽपि ईशधातोः वरच् प्रत्ययं कृत्वा सम्पादनीयः। एवञ्च भूतानां महेश्वरः भूतमहेश्वरः महाश्चासौ ईश्वरश्चेति महेश्वरः। भूतानां महेश्वरो भूतमहेश्वरः इत्येवं षष्ठी तत्पुरुषसमासो वक्तव्यः। भूतानां महानयम् ईश्वरः। अवान्तर ईश्वराः अनेके वर्तन्ते। अयं च परमेश्वरः महान् ईश्वरः इत्येवं भूतमहेश्वरः इति शब्दः भूतमहेश्वराय नमः इति प्रयोक्तव्यं। तदनन्तरम् आदिदेवः इति। द्योतनात् देवः इति अच् प्रत्ययः। आदान्यधातोः अच् प्रत्ययः। आदान्यधातोः अच् प्रत्ययं कृत्वा आदान्यधातः अधिकरणे किप् प्रत्ययं कृत्वा आदिः इति शब्दः आदौ सम्पादनीयः। सर्वभूतानि आदीयन्ते अस्मिन् इति आदिः। अनन्तरं द्योतनात् देवः। तत्र अच् प्रत्ययः। आदिश्चासौ देवश्चेति आदिदेवः। आदीयन्ते सर्वम् अस्मिन् इति आदिः। अयम् आदिश्च भवति देवश्च भवति इति कृत्वा आदिदेवः इति शब्दः। आदिदेवाय नमः। महादेवः इति तदनन्तरं नाम। महांश्चासौ देवश्चेति महादेवः। देवशब्दस्तु पूर्वदेव दिवधातोः अच् प्रत्ययं कृत्वा देवः इति। महादेवाय नमः। देवेशः इति तदनन्तरं नाम। देवानाम् ईशः देवेशः सुलभम्। ईशः इत्यत्र ईशधातोः तप्रत्यये ईशः। सर्वदेवानाम् अपेक्षया प्राधान्यात् देवेशः देवानां नियन्ता इत्यर्थे देवेशः। देवेशाय नमः। अन्तिमं नाम देवभृद्गुरुः इति। देवभृद्गुरुः। अत्र भृञ्धातुः वर्तते। भृञ्धातोः तुक् प्रत्यये भृत् इति भवति। देवान् बिभर्ति
इति देवभृत् शुक्राचार्यः शक्रः इत्यर्थः शुक्रः न शुक्राचार्यो न शक्रः इन्द्रः देवेन्द्रः इत्युच्यते खलु सः शुक्राचार्योऽपि ग्रहीतुं शक्यते सः देवगुरुः इत्यभिप्रायेण अथवा इन्द्रः गृह्यताम् देवभृत् तेषां तस्यापि गुरुः इत्यर्थे देवभृत् गुरुः इति अथवा देवभृच्चासौ गुरुश्चेति देवभृत् गुरुः इति कर्मधारयो वा इन्द्रस्वरूपोऽपि भवति एवं सर्वेषां गुरुश्च भवति इति वा भगवत्स्तुत्यर्थम् अस्य नाम्नः प्रयोगः सम्भवति इति देवभृत् गुरुः देवभृत् गुरवे नमः इति चतुर्थ्यां प्रयोक्तव्यम्।